श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। आकाशनगरीश सुप्रभातम्। उद्यत्कोटिदिवाकरेन्दुसुभगं पीताम्बरालङ्कृतं नानाभूषणभूषितं नवगणश्यामं प्रसन्नाननं लावण्याम्बुनिधं निरस्तलवनं श्रीशङ्खचक्रार्चितं श्रीवैकुण्ठपुराधिपं शुभतनुं भूम्याः प्रतिं संश्रये। मार्केण्डेयमहातपः फलतया श्रीव्योमपुर्यां पुरा सञ्जाता परिणीय तत्पुरपतिं त्यक्त्वा रसं सैन्धवं भक्तानामभयप्रदाननिरता फुल्लारविन्देक्षणा सेयं पुष्यतु मङ्गलान्युदिनं सर्वाणि सर्वं सहा। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमाह्निकम्। उत्तिष्ठोदिष्ट सर्वेश उत्तिष्ठ धरणीपते। उत्तिष्ठाभ्रपुराधीश लोकानां मङ्गलं कुरु। तव सुप्रभातममलाय ते क्षणे भगवन् मृकुण्ड सुतपुत्रि शोभने करुणामयैस्तव कटाक्ष तल्लजैः अभिरक्ष नो धरणिदेवी तावकान्। मातर्महेश्वरि मुकुण्डकुलावतीर्णे स्यायत्तकान्तविभवे सरसीरुहाक्षी त्वं जागृहि श्रुतिसुखस्तु स्तुतिगीतवाद्यैः श्रीश्रीनिवासदयते तव सुप्रभातम्। प्राच्यामुदेति दिशि दीपशिखेव भानुः विप्राः स्वकर्मनिरताः प्रणमन्ति सन्ध्याम्। उत्तिष्ठ भूस्तनतटद्वयमद्य सुप्त वैकुण्ठपुर्यधिपते तव सुप्रभातम्। भृजङ्चितानि मधुवन्ति विकस्वराणि पुष्पाणि पूजयितुमर्च्यमुपाहरन्तः द्वारान्तिके विधिमुखा प्रतिपालयन्ति श्रीव्योमपत्तनपते तव सुप्रभातम्। गेयं भवन्तमुपवीणयितुं प्रवृत्तान् कासारभूकलिविरोधि महच्चटारीन् द्वारे स्थिताननुगृहाण शुभैकटाक्षैः आकाशपत्तनपते तव सुप्रभातम्। वैकुण्ठनाथ इति सूरिनुतोऽसि शुद्धम् आनन्दमालय विमानमुदैरयंस्ते निद्रापिते निखिलरक्षणचिन्तनैव दासान् विलोकय विभो तव सुप्रभातम्। चेत्रे मुकुण्डसुधदिव्यतपःसमृद्ध्यै त्वं सन्निधाय तुलसी विपिनेऽवतीर्णं भूमिं प्रियामनगयां परिरभ्य शेषे बुध्यस्व भोः सहतया तव सुप्रभातम्। भूदारतामुपगतो जलधेर्धरित्रीं प्रगृह्यदार्हि भवान् किमु तत्क्षमेन भूदार एव शयितोऽत्र भुवः कुचाद्रौ शान्तश्रमोऽनु भगवन् तव सुप्रभातम्। पुण्यं तवावतरणात् श्रवणं वनं च त्याज्यं बभूव लवणं परिणेतुमुर्वीं भव्ये क्षणेन भवतः कृतिनो भवेम स्वापं विमुञ्च धरणीश्वर सुप्रभातम्। मुक्तामयो मणिमयः कनकस्वरूपो वैकुण्ठदिव्यनगरी निलयो निजश्च स्वामीति पञ्चविधमेष शतारिसूरिः त्वामुद्गृणाति भगवन् तव सुप्रभातम्। श्रीनाथयामुनयतीन्द्रमुखामहान्तः अहोरात्रपुष्करिणिकाविहितावगाहाः दामन्तिकेञ्जलिभृतः प्रतिपालयन्ति त्वां व्योमपत्तनपते तव सुप्रभातम्। वेदान्तदेशिक मणिर्गुणरत्नसिन्धुः भक्तोद्गुणान् अघटितं घटयन्तमत्र त्वां सेवितुं श्रितजनैः सह सन्निधत्ते श्रीव्योमपुर्यधिपते तव सुप्रभातम्। वैकानसेन विधिनार्चितपादपद्म वैकुण्ठपर्युधिपते विनतार्तिहारिन् त्वद्वैश्वरूप्य भवानुभवोत्सुकान् धन्यान् विदेहि धरणिप्रिय सुप्रभातम्। श्रेयो निदानमिदमेव समस्तजन्तोः इत्याशयं करुणया स्वपदारविन्दं निर्दिश दर्शयसि भूमिपते करेण त्वं दक्षिणेन भगवन् तव सुप्रभातम्। बद्ध्वाञ्जलिं दुरितकृद्गरिरत्रकेति। पार्श्वस्तया वसुधया कृपयानुयुक्तः एषेति दक्षिणकरेण पदारविन्दं नैजं प्रदर्शयसि भूप्रिय सुप्रभातं। मामाश्रितस्य सुमतेरतिभीषणोऽपि संसारसागरयान् भवतीति नूनं हस्तेन सूचयसि नाथ कटिस्थितेन वामेन भूमिकमितस्तव सुप्रभातं। मद्विप्रयोगपरिखिन्नशटारिसूरी संश्लेषदं गगनपत्तनमेतदासीत् हातुं तदेतदुचितं न कदाचनेति त्वां नित्यवासमिह वाञ्छसि सुप्रभातम्। आकाशदिव्यनगरेश शुभां त्वदीयां मूर्तिं भजेय सततं दयतां भवान् मे पश्चाद्भवं प्रति भयं न हि कामयेति आचष्टते कल्किरिपुस्तव सुप्रभातम्। अल्पास्थिरं विपरीतः फलमीश्वरादीन् नाहं स्मरामि दिवि तेऽनुभवादिलिप्से भूवल्लभेत्य कथयत् तव सन्निधाने पट्सुक्तिकारकलिजत्तव सुप्रभातम्। कुक्षौ स्थितिं तदनुजन्म जरामृतिश्च त्वद्विस्मृतेर्मुहुरगां कुपुरादिनाथ इत्यभ्यदात्रिजदशां भवतः समीपे भूम्याः पते कलिरिपुस्तव सुप्रभातं। त्वं श्रीष्टदिव्यभुवने समयं विधाय प्राप्तो पृथग्वनमिदं जगतो विभूत्यै व्याजो मुकुन्दतनयस्य तपोवतारे तस्याश्च ते च वसुधाधव सुप्रभातम्। निर्निद्रपद्मसुभगं नयनाम्बुजं ते वैकुण्ठसीमनि निषेव वियत्पुरेऽस्मिन् नित्याः सुषुप्तिसुषमामनुभूय तृप्ता निद्रां विमुञ्च धरणीश्वर सुप्रभातं। भाग्येन केनचन किङ्करतादिराज्यं भक्ता जना भुवि भवत्कृपया प्रपन्नाः भोगैः समर्चयितुमीश भवत्प्रतीक्षाः भूमीश जागृहि विभो तव सुप्रभातं। रूपेषु पञ्चसु परं तव दिव्यमाद्यं व्यूहस्तथा विभवसंयम तान्तरं च अर्चेति तेषु चरमे कृतिनो रमन्ते एतान् विलोक्य महीश्वर सुप्रभातं। सूरीश्वरैर्बहुमते षटकोपमुख्यैः अष्टोत्तरे सति शते भगवस्तलानां सौलभ्यमभ्यधिकमत्र पुरे वितन्वन् वीक्षस्व नः क्षितिपते तव सुप्रभातं। तत्सेवया तव गुणावलिकीर्तनेन त्वद्भुक्तभोगरसतत्त्वदनन्यभक्त्या कालं समस्तमिह नः सफलं चिकीर्षून् प्रीत्यावलोकय महेश्वर सुप्रभातम्। अप्राकृतं श्रुतिशतोक्तमकालकाल्यम् आनन्दसान्द्रमनघं परमं पदं तद् त्यक्त्वा गतस्त्वमवनेरवनाय देव सर्वं सहेश भगवन् तव सुप्रभातं। शारीरकादिकरणद्रमिडप्रबन्धः दुग्धां दिनिर्मतनजैर्गुणदिव्यरत्नैः वेदान्तदेशिकगुरुग्रथितां सुमालां कण्ठे कुरु क्षितिपते तव सुप्रभातं। एलादिसंस्कृतसुगन्धिनदीजलाढ्यैः हेमैर्घटैर्निजशिरोरिव विधृतैर्लसन्तः त्वत्किङ्करास्तवाभिषेककृते समेताः तानादिशावनिपते तव सुप्रभातं। कालोचिता गुणनिधे विविधासपर्याः भक्त्या यथाधिकरणं प्रविधातु कामाः उत्थानमन्त्र भवतः प्रतिपालयन्ति वैकुण्ठपुर्यधिपते तव सुप्रभातं। त्वक्तोऽधिका पुरुषकारतया धरित्री तुल्या त्वया च फलदातृताभ्याम् उत्थाकृतित्रयविशिष्टगृहिण्युपेत वैकुण्ठपुर्यधिपते तव सुप्रभातम्। आकाशपत्तनपते तव सुप्रभातम्। एतज्जना प्रतिदिनं भवतः समीपे प्रातः पठन्तु सकलं शुभमाप्नुवन्ति त्वत्पादपद्ममधुपानरता भवन्तु इति आकाशनगरीश सुप्रभातं समाप्तम्।